तत्तु जागृत स्वप्न सुषुप्त्यादि प्रपंचम यत् प्रकाशते तत् ब्रह्माहमिज्ञात्वा सर्वबन्धैः प्रमुच्यते यो वेदादौ स्वरा प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य तत्त्वज्ञानस्य यः परस्य महेश्वरः दर्शनदृश्यानां विरामो यत्प्रवादवेत्तु दृष्टिस्तत्रैव कर्तव्या मनसहस्रावलोकने अन्तःपूर्णं बहिर्पूर्णं पूर्णकुम्भं निवाम्बसे अन्तः शून्यं बहिर्शून्यं शून्यकुम्भं निवाम्बरे ईशाना सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपति ब्राह्मणोऽधिपतिः ब्रह्म शिवो मे अस्तु सदा शिवो।